ओम नमो देव्याय महादेव्याय शिवाय सततं नमो नमो पवित्राय भद्राय नियता पिनतास्मै रुद्राय नमो नित्याय गज्जाय धात्रे नमो नमः जस्नाय चंद्ररूपाणाय शुकाय सततं नमः कल्याणाय पिनता बुद्धाय सिद्धाय कर्मो नमो नमः निजतै भूताय महालक्ष्मै शिवानाय नमो नमो नमः दुर्गावाय दुर्गापराय दुर्गसरावाय सर्वकान्याय खत्तय ततव कृष्णाय धर्माय सततं नमः ओशीशोमा रुद्रावाय नमस्ताय नमो नमः नमः जगत्प्रतिष्ठावाय देवकत्राय नमो नमः या देवी सर्वभूतेषु विष्णुमयति सतस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चैतन्यताय विधायते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु हृद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु रातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शैतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इंद्राणीनाय मुदिरात्र